ओं नमो वेंकटेशाय। आध्यात्मिक विशेषाणां कृते स्वागतम्। आदौ प्रधानांशाः। काकिनाडनगरे प्रवृत्तः श्रीनिवास कल्याणोत्सवः। वेंकटनाथस्य दर्शनेन भक्तजनेभ्यः महदानन्दः। तिरुचानूरु क्षेत्रे भविष्यति कार्तिक ब्रह्मोत्सवः। समीक्षा समावेशे तिरुपति संयुक्त कार्यनिर्वहणाधिकारिणा सूचनाः। ब्रह्मोत्सवे पद्मावती देव्याः वीक्षणम्। तिरुचानूरु ब्रह्मोत्सवमधिकृत्य विशेष विवरणम्। तिरुमल तिरुपति देवस्थानस्य निर्वहणे आंध्रप्रदेशस्य पूर्व गोदावरी जनपदस्य काकिनाडा नगरे भगवतः कल्याणोत्सवः वैभवेन प्रवृत्तः। शनिवासरे सायंकाले सहस्रशः भक्तानां समक्षमे अयं कार्यक्रमः प्रवृत्तः। रमणीयतया निर्मितायां वेदिकायां श्रीदेवी भूदेवी सहितं श्रीनिवासम् उपावेश्य विश्वक्सेनाराधनापूर्वकम् आगमोक्तविधानेन श्रीनिवासस्य कल्याणोत्सवम् अर्चकाः निर्वर्तितवन्तः। भगवतः दिव्य परिणयोत्सवं वीक्ष्य भक्ताः कृतकृत्याः अभवन्। तिरुचानूरु क्षेत्रः कार्तिक ब्रह्मोत्सवः महता वैभवेन भविष्यति। एतदर्थम् आगतेभ्यः भक्तेभ्यः सर्वविध व्यवस्थाः परिकल्पनीयाः इति तिरुमल तिरुपति देवस्थानस्य जैवो श्री पोला भास्कर वर्यः अवोचतु। अस्य मासस्य 8 दिनाङ्कतः 16 दिनाङ्कपर्यन्तं ब्रह्मोत्सवः अत्र महता वैभवेन प्रचलिष्यति। शनिवासरे सायंकाले तिरुचानूरु क्षेत्रस्य तोळप्प गार्डन्स् मध्ये श्री भास्कर वर्यः विविध शाखाधिकारिभिः सह ब्रह्मोत्सव सिद्धता विषये समीक्षा समावेशम् अकरोत्। वाहन सेवायाः पूर्वं धार्मिक सांस्कृतिक कार्यक्रमाणां विषये कलाकाराणाम् आवासादि विषये अपि अस्मिन् सन्दर्भे अधिकारिभ्यः आदेशम् अददात्। तिरुचानूरु क्षेत्रे श्री पद्मावती देव्याः ब्रह्मोत्सवः डिसेम्बर् मासस्य 8 दिनाङ्कतः 16 दिनाङ्कपर्यन्तं महता वैभवेन भविष्यति। तदा प्रातःकाले रात्रौ च वाहनसेवाः महता वैभवेन भविष्यन्ति। वाहनसेवानां विशेष कार्यक्रमविषये वयमिदानीं जानीमः। तिरुचानूरु क्षेत्रस्य पद्मावती देव्याः आलये अत्यन्त रमणीयतया तिरुमल क्षेत्रे यथा उत्सवाः प्रचलन्ति तथैव उत्सवाः प्रचलन्ति। तिरुमल तिरुपति देवस्थानस्य निर्वहणे एते उत्सवाः प्रचलिष्यन्ते। अस्य मासस्य 8 दिनाङ्कतः देव्याः ब्रह्मोत्सव कार्यक्रमः महता वैभवेन प्रचलिष्यति। उत्सवाङ्गतया देवी प्रातःकाले रात्रौ च वाहनसेवासु भक्तेभ्यः अनुग्रहं ददाति। देव्याः वाहनसेवा विशेषान् तथैव वाहनसेवा दर्शनेन विद्यमानफलानां विषये इदानीं विचारणं कुर्मः। ब्रह्मोत्सवस्य आरंभ संकेतरूपेण ध्वजारोहण कार्यक्रमः प्रचलति। ध्वजारोहणस्य दर्शनेन तत्प्रसादप्राप्त्या च सन्तानप्राप्तिर्भवति इति आगमशास्त्रेषु उच्यते। ब्रह्मोत्सवस्य प्रथमे दिवसे रात्रौ पद्मावती देवी लघुशेषवाहनम् अधिरुह्य विहरति। अस्याः वाहनसेवायाः दर्शनेन भक्ताः योगसिद्धिं प्राप्नुवन्ति। द्वितीय दिवसे प्रातः देव्याः महाशेषवाहनसेवा प्रचलति। महाशेषवाहनसेवायाः दर्शनेन पापनिवारणं परमपदप्राप्तिश्च भवति। तथैव द्वितीय दिवसे रात्रौ श्री सरस्वती देव्याः अलङ्कारे पद्मावती हंसवाहनम् अधिरुह्य भक्तान् अनुगृह्णाति। सरस्वती रूपिण्याः पद्मावत्याः वीक्षणेन विवेकज्ञानं सिद्ध्यति इति जनानां विश्वासः। तृतीय दिवसे प्रातः पद्मावती देव्याः मौक्तिकमण्डपवाहनसेवा प्रचलति। मौक्तिकानां दर्शनेन मनःशान्तिः भवति इति प्रसिद्धः विषयः।
तथैव तृतीयदिवसे रात्रौ देव्याः सिंहवाहनसेवा रमणीयतया प्रचलति। सिंहाधिरूढां पद्मावतीं वीक्ष्य भक्ताः सर्वैश्वर्यान् प्राप्नुवन्ति। ब्रह्मोत्सवस्याङ्गतया चतुर्थे दिवसे प्रातःकाले पद्मावती देव्याः कल्पवृक्षवाहनसेवा आकर्षकतया प्रचलति। कल्पवृक्षवाहनाधिरूढा पद्मावती देवी सर्वविध कामान् ददाति। चतुर्थदिवसे रात्रौ पद्मावती देव्याः हनुमद्वाहनसेवा प्रचलति। आञ्जनेयस्य अनुग्रहेण बलं कीर्तिं धैर्यं च भक्ताः प्राप्नुवन्ति। पंचमे दिवसे प्रातःकाले देव्याः आन्दोलिकासेवा प्रचलति। सर्वदुःखनिवारकसेवा एषा भवति। ब्रह्मोत्सवस्य पंचमे दिवसे रात्रौ पद्मावती देव्याः सुवर्णगजवाहनसेवा प्रचलति। अत्र सहस्रशः भक्ताः देव्याः वाहनसेवां वीक्ष्य सर्वार्थान् प्राप्नुवन्ति। षष्ठदिवसे प्रातःकाले सर्वभूपालवाहने देव्याः दर्शनम्। सर्वभूपालवाहनस्थायाः महालक्ष्म्याः दर्शनेन राज्यप्राप्तिर्भवतीति जनानां विश्वासः। तस्मिन्नेव दिने रात्रौ पद्मावती देव्याः गरुडवाहनसेवा आकर्षकतया प्रचलति। गरुडाधिरूढायाः महालक्ष्म्याः अनुग्रहेण ज्ञानवैराग्यसिद्धिः। सप्तमे दिवसे प्रातःकाले वीरलक्ष्मीः सूर्यप्रभावाहनम् अधिरुह्य भक्तान् अनुगृह्णाति। सूर्यप्रभावाहनदर्शनेन आरोग्यसिद्धिः, ऐश्वर्यप्राप्तिः, सन्तानप्राप्तिश्च भवति। सप्तमदिवसस्य रात्रौ चन्द्रसहोदर्याः चन्द्रप्रभावाहनसेवा प्रचलति। चन्द्रप्रभाधिरूढायाः देव्याः दर्शनेन सर्वपुण्यप्राप्तिः। ब्रह्मोत्सवस्य अष्टमे दिवसे प्रातःकाले महारथसेवा प्रचलति। रथाधिरूढा भगवती सर्वान् भक्तान् अनुगृह्णाति। अष्टमदिवसस्य रात्रौ देव्याः अश्ववाहनसेवया ब्रह्मोत्सवस्य वाहनसेवाः समाप्तिं गमिष्यन्ति। अश्ववाहनसेवायाः दर्शनेन इन्द्रियनिग्रहप्राप्तिर्भवति। नवमे दिवसे प्रातःकाले अत्यन्तवैभवेन पद्मपुष्करण्यां देव्याः तीर्थोत्सवः प्रचलति। पंचमी तीर्थत्वेन प्रसिद्धे अस्मिन् उत्सवे भक्ताः लक्षशः समागत्य पद्मसरोवरे पुण्यस्नानम् आचरन्ति। चक्रस्नाने तथा अवभृतस्नाने भागग्रहणेन ब्रह्मोत्सवस्य सर्वविध पुण्यप्राप्यत इति भक्तानां महान् विश्वासः। कार्तिकमासः पुण्यदायकमासः, महाविष्णोः प्रीतिकरमासश्च। अस्मिन् सन्दर्भे दामोदरव्रतादिकं सर्वत्र आचरन्तः वर्तन्ते। तथैव वनभोजनानाम् आयोजनमपि प्रचलति। विविधस्थानेषु एतादृशकार्यक्रमाः प्रचलन्ति। तथैव तिरुमलक्षेत्रे अपि वनभोजनस्य व्यवस्था परिकल्पिता वर्तते। अद्य तिरुमलक्षेत्रस्य पार्वेटमण्टपस्य समीपे अयं कार्यक्रमः तिरुमलतिरुपतिदेवस्थानद्वारा आयोजितः वर्तते। एतदर्थं तिरुमलतिरुपतिदेवस्थानेन सर्वविधव्यवस्थाः परिकल्पिताः वर्तन्ते। अस्मिन् सन्दर्भे भगवतः आर्जितसेवाः निरस्ताः वर्तन्ते। तिरुपतिस्थ कपिलतीर्थे कार्तिकमासं पुरस्कृत्य विशेषपूजाः तथैव होमादिकं निर्वर्तयन्तः सन्ति। तिरुमलतिरुपतिदेवस्थानस्य निर्वहणे एते कार्यक्रमाः प्रचलन्ति। अस्मिन् सन्दर्भे रुद्रहोमं निर्वर्तितवन्तः। आलयप्राङ्गणस्य वेदिकायां कामाक्षी सहित कपिलेश्वरस्य विशेष अलङ्कारणं कृत्वा तत्र भगवतः विग्रहं संस्थाप्य रुद्रजपं रुद्रहोमं च निर्वर्तितवन्तः। तथैव लघुपूर्णाहुतिं समर्पितवन्तः। वैकुण्ठैकादशी सन्दर्भे आङ्ग्ल नूतन वत्सरारम्भ सन्दर्भे च तिरुमलक्षेत्रं प्रति अधिकसंख्याकाः भक्ताः समागमिष्यन्ति। एतेषां भक्तानां रक्षणविषये तिरुमलतिरुपतिदेवस्थानस्य निगाविभागः तथैव चित्तूरुजनपदस्य आरक्षकविभागश्च नितरां सावधानः वर्तते। अस्मिन् सन्दर्भे वाहनानां शोधकार्यक्रमं विशेषतया कुर्वन्तः वर्तन्ते। शनिवासरे सायङ्काले तिरुमलक्षेत्रस्य विविधस्थानेषु आरक्षकविभागाधिकारिणः परीक्षां निर्वर्तितवन्तः। रायलसीमा डीआईजी श्री सत्यनारायणवर्यः, तिरुपति अर्बन जिल्ला एसपी श्री गोपीनाथ जट्टिवर्यः विविधस्थानेषु परिशीलनं कृतवन्तः। तथैव भद्रताविषये उद्योगिभ्यः सूचनाः अकुर्वन्। तिरुपतिस्थ श्री कोदण्डरामस्वामिनः आलये शनिवासरे सायङ्काले भगवतः आन्दोलिकासेवा प्रवृत्ता। सीतालक्ष्मणसहितः कोदण्डरामः रमणीयतया अलङ्कृत्य भक्तेभ्यः दर्शनम् अददात्। अस्मिन् सन्दर्भे विविधस्थानेषु भक्ताः समागत्य भगवते मङ्गलनीराजनं निवेदयन्। बेंगळूरु महानगरे श्री करुमारियम्म आलये 19 वार्षिकोत्सवः महता वैभवेन प्रचलति। करुमारियम्म देव्याः विशेषपूजादिकम् अस्मिन् सन्दर्भे निर्वर्तितवन्तः। लोकक्षेमार्थं चण्डिका होमोऽपि निर्वर्तितवन्तः। आलय प्राङ्गणे कलशप्रतिष्ठापनापूर्वकं विशेष कार्यक्रमान् आयोजितवन्तः आसन्।
अस्मिन् सन्दर्भे अष्टोत्तरशतद्रव्यैः अभिषेककार्यक्रमं तथैव पूर्णाहुतिकार्यक्रमं च निर्वर्तितवन्तः। भाग्यनगरे सीतारामयोः कल्याणोत्सवः यथाविधि प्रवृत्तः। भद्राचलात् आनीतानां मूर्तीनां संस्थापनं कृत्वा वेदविद्वांसः शास्त्रविधिमनुसृत्य कल्याणोत्सवं निर्वर्तितवन्तः। अस्मिन् सन्दर्भे वेदपारायणादिकार्यक्रमाश्च प्रवृत्ताः। अस्मिन् सन्दर्भे प्रवृत्तः अक्षतारोपणकार्यक्रमः रमणीयतया अभवत्। अस्मिन् सन्दर्भे सीतारामयोः कल्याणोत्सवस्य वैशिष्ट्यं श्री चेन्नजियर् स्वामिपादाः भक्तेभ्यः व्यवृण्वन्। भाग्यनगरस्य मेहदीपट्टणं मध्ये विद्यमाने श्री गणपतिदेवालये विग्रहप्रतिष्ठापनोत्सवः प्रवृत्तः। अस्मिन् सन्दर्भे आगमविद्वांसः जलाधिवासं, क्षीराधिवासं, पुष्पाधिवासं च निर्वर्त्य गणपतेः शिवलिङ्गस्य च प्रतिष्ठापनाम् अकुर्वन्। आलयप्राङ्गणे होमकार्यक्रमः प्रवर्तितः। विविधपुष्पैः आलयस्य रमणीयालङ्कारं कृतवन्तः आसन्। निजामाबाद जनपदस्य सदाशिवनगरमण्डलस्य इसन्नपल्ली प्रान्ते विद्यमाने श्री कालभैरवस्वामिनः आलये तिर्नक्षत्रोत्सवकार्यक्रमः निर्वर्तितः। कालभैरवस्य मूलमूर्तिम् अस्मिन् सन्दर्भे नमक चमकमन्त्रैः अभिषिक्तवन्तः। ततः परं भगवतः रमणीयालङ्कारं कृत्वा धूपदीपनैवेद्यादिकं समर्पितवन्तः। कालभैरवस्य उत्सवमूर्तये डोलोत्सवं निर्वर्तितवन्तः। तमिळ्नाडु राज्यस्य कुम्भकोण समीपे विद्यमाने श्री सूर्यनारायणस्वामिनः आलये लोकक्षेमार्थं होमं, नवग्रह आराधनाम्, अभिषेकादिकार्यक्रमान् आयोजितवन्तः। अस्मिन् सन्दर्भे आलये शैवागमपण्डिताः शिवपुराणस्य पठनम् अकुर्वन्। कर्नाटकराज्यस्य बळ्ळारिनगरे विद्यमाने श्री राघवेन्द्रस्वामिनः मठे मूलबृन्दावनस्य अभिषेकं निर्वर्तितवन्तः। अस्मिन् सन्दर्भे विविध फलरसैः अभिषेकं कृत्वा रमणीयतया अलङ्कारं निरवहन्। ततः परं मङ्गलनीराजनादिकं निर्वर्तितवन्तः। कार्तिकमासं पुरस्कृत्य विविध देवालयेषु दीपोत्सवादिकार्यक्रमाः प्रवर्तिताः। तथैव अभिषेकाः, पुण्यस्नानादिकार्यक्रमाश्च प्रवृत्ताः। तेषां कार्यक्रमाणां विवरणम् इदानीं पश्यामः। दक्षिणकाशीति सुप्रसिद्धे श्रीकाळहस्तीश्वरक्षेत्रे लक्षबिल्वार्चनां, लक्षकुङ्कुमार्चनाञ्च निर्वर्तितवन्तः। कार्तिकमासं पुरस्कृत्य लोककल्याणार्थसङ्कल्पेन 10 दिनं यावत् बिल्वार्चना कार्यक्रमं, कुङ्कुमार्चनाञ्च अत्र निर्वर्तयन्ति। अस्मिन् सन्दर्भे गणपतिपूजां, कलशस्थापनं, पुण्याहवाचनं च निर्वर्तितवन्तः। वरंगल नगरस्य यर्रगट्टु श्री वेंकटेश्वरस्वामिनः आलये गोविन्दनाम संकीर्तन पूर्वकं कार्तिकमासोत्सवम् आचरितवन्तः। तिरुमल तिरुपति देवस्थानद्वारा अत्र विविध धार्मिक कार्यक्रमाः आयोजिताः वर्तन्ते। श्री वेंकटेश्वर स्वामिनः आलये सामूहिक कुङ्कुमार्चना कार्यक्रमः प्रवर्तितः। ततः पूर्वं श्री वेदव्यास श्रीराम भट्टाचार्यवर्यः भगवतः लीलावैभवं प्रदर्श्य हरिकथा कालक्षेपम् अकरोत्। करींनगर जनपदस्य धर्मगिरी श्री लक्ष्मी नृसिंहस्वामिनः आलये नारसिंह होमं निर्वर्तितवन्तः। आलयस्य कार्तिक मासोत्सवानाम् अंगतया
अयं हामकार्यक्रमः आयोजितः आसीत्। तथैव श्री वेंकटेश्वरस्वामिनः सन्निधौ कालसर्पदोषनिवारणार्थं पूजां निरवहन्। कर्नूलु जनपदस्य नन्द्यालनगरस्य शिवालये कोटिदीपोत्सवः प्रवृत्तः। कार्तिकमाससन्दर्भे अयं दीपोत्सवकार्यक्रमः आयोजितः आसीत्। अत्र अधिकसंख्याकाः भक्ताः समागत्य दीपान् ज्वालितवन्तः। आलयस्य निर्वाहकाः अखण्डज्योतिज्वालनम् अकुर्वन्। तथैव कर्नूलनगरस्य श्री चौडेश्वरी आलये कार्तिकदीपोत्सवः प्रवृत्तः। अस्मिन् सन्दर्भे भक्ताः समागत्य देव्याः सन्निधौ दीपार्चनाम् अकुर्वन्। अधिकसंख्याकाः महिलाः अस्मिन् कार्यक्रमे उपस्थिताः आसन्। गुंटूरु जनपदस्य मंदाड समीपे विद्यमाने श्री वेणुगोपालस्वामिनः आलये दीपोत्सवः आकर्षकतया अभवत्। कार्तिकमासं पुरस्कृत्य अयं कार्यक्रमः अत्र आयोजितः। कडपनगरस्य बेस्तवारिवीथ्यां ग्रामदेवतायाः पुरतः कार्तिकदीपोत्सवः आचरितः। अस्मिन् सन्दर्भे शिवपार्वत्योः तथैव ग्रामदेवतायाश्च पुरतः महिलाः समागत्य पूजादिकं निर्वर्तितवत्यः। ततः परं कर्पूरमङ्गलनीराजनं भक्ताः न्यवेदयन्। सिकंदराबाद नगरस्य कमलानगरस्य श्री सहस्ररामलिंगेश्वरस्वामिनः देवालये रुद्राभिषेककार्यक्रमः अभवत्। कार्तिकमासं पुरस्कृत्य अयम् अभिषेककार्यक्रमः आयोजितः आसीत्। अभिषेकात् परं सहस्ररामलिंगेश्वरं विशेषतया अलङ्कृत्य मङ्गलनीराजनं न्यवेदयन्। तमिळुनाडु राज्यस्य मन्नार्गुडी प्रान्ते विद्यमाने श्री काशी विश्वनाथस्वामिनः आलये कार्तिकमासोत्सवः वैभवेन प्रचलति। अत्रत्य कालभैरवस्वामिनः पुरतः भक्ताः पूजादिकं निर्वर्तितवन्तः। तथैव आलयप्राङ्गणे विद्यमानायां यागशालायां विशेषहोमादिकार्यक्रमाः निर्वर्तिताः। कालभैरवस्वामिनः मङ्गलाभिषेकं वीक्ष्य भक्ताः कृतार्थाः अभवन्। तमिळुनाडु राज्यस्य सुप्रसिद्धे श्रीरङ्गक्षेत्रे श्रीरङ्गनाथस्वामिनः आलये कार्तिकमासोत्सवः प्रचलति। अत्र श्रीरङ्गनाच्यार् डोलोत्सवकार्यक्रमः प्रवृत्तः। अस्मिन् सन्दर्भे डोलोत्सवमण्डपे देव्याः आनयनं कृत्वा डोलोत्सवं मन्त्रोच्चारणपूर्वकं निरवहन्। अस्मिन् सन्दर्भे अधिकसंख्याकाः भक्ताः आगत्य देव्याः कृपापात्राः अभवन्। काशी महाक्षेत्रे मारवाड़ी संघस्य निर्वहणे भागवत प्रवचन सप्ताह कार्यक्रमः प्रवर्तितः। अस्मिन् सन्दर्भे रुक्मिणी कल्याणस्य प्रवचन कथामृत कार्यक्रमः प्रवर्तितः। तथैव कलाकाराः रुक्मिणी कृष्णयोः वेशधारणेन कल्याणघट्टस्य रमणीयं प्रदर्शनम् अकुर्वन्। श्रीकाकुळं नगरे कार्तिक कला उत्सवाः रमणीयतया समारब्धाः। कार्तिकमासस्य सन्दर्भे अयम् उत्सवः आयोजितः वर्तते। अस्मिन् सन्दर्भे पारिजात नृत्यरूपकस्य आयोजनं कृतवन्तः आसन्। गुंटूरुनगरे पाठ पद्यम् इति नाम्ना दिनत्रयात्मक सांस्कृतिक कार्यक्रमः आयोजितः वर्तते। अस्मिन् सन्दर्भे बालाः पौराणिकपद्यानां तथैव मधुरगीतानाम् आलापनं कृतवन्तः। आध्यात्मिकविशेषाः एतावता समाप्ताः। पुनः अद्य मध्याह्ने प्रसार्यमाणे तेलुगुभाषायाः आध्यात्मिकविशेषे पुनर्मिलामः। ओं नमो वेंकटेशाय।